ॐ ऋचं वाचं प्रपद्ये मनोजजुः प्रपद्ये सामप्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहोजो मयि प्राणापानौ। अयं पाठः जैमिनीयन्यायमालायाः प्रथमे अध्याये द्वितीयपादे प्रथमाधिकरणम्। जैमिनीयन्यायमालायां द्वितीयपादे अर्थात प्रथमाध्यायस्य द्वितीयपादे प्रथमाधिकरणम्। तस्मिन् अधिकरणे किं वर्तते, कस्य विषयस्य निरूपणमस्ति, कः विषयः निरूपितः वर्तते। आकरग्रन्थे अस्य अधिकरणस्य नाम अस्ति अकार्यबोधकवाक्यप्रामाण्याधिकरणम्। अकार्यबोधकवाक्यप्रामाण्याधिकरणम्। सामान्यानां कृते अर्थवादभागस्य प्रामाण्याधिकरणम्। अर्थवादभागः प्रमाणं भवति न वा भवति, तस्मिन् विषये चिन्तनम्। प्रामुख्येन प्रथमे पादे तो विधिभागस्य चोदनांशस्य प्रामाण्यं स्पष्टीकृतं साधितम्। इदानीं यतो हि विधिः किं भवति, विधिरत्यन्तमप्राप्तनियमः पाक्षिके सति, तो अत्यन्तस्य अप्राप्तस्य अर्थस्य बोधकः विधिः। येन विधिना मनुष्यः प्रेरितो भवति, आदिष्टो भवति, त्वया इदं कर्तव्यं। वेदस्य विधि आदेशः वर्तते। अद्य तदतिरिक्तस्य अर्थवादभागस्य प्रामाण्यविषये चिन्तनम्। अर्थवादभागः चिन्तनं भवति न वा भवति इति वर्तते चिन्तनस्य विषयः। कथयति जैमिनीयन्यायमालायां माधवाचार्यः, वायुर्वा इत्येव मादेः अर्थवादस्य मानता न विधेयेस्ति धर्मे किं वासौ तत्र विद्यते। विध्यर्थवाद शब्दानां मिथोपेक्षा परीक्षयात् नास्त्येकवाक्यता धर्मे प्रामाण्यं संभवेत् कुतः। विध्यर्थवादौ साकांक्षौ प्राशस्त्यपुरुषार्थयोः तेनैकवाक्यता तस्माद् वाक्यानां धर्ममानता। वादोक्तहेत्वपेक्षत्वान्न विधेर्मानतेति चेत् सत्यन्वयस्तुतिद्वारा नापेक्षेति गुरुर्जगौ। नापेक्षेति गुरुर्जगौ इति वर्तते अयं भावः। यत् वायुर्वा इत्येवम् आदि अर्थवादस्य मानता न विधेयेस्ति धर्मे किं वासो तत्र विद्यते। वायुर्वात्वा मनुर्वात्वा वायुर्वात्वा। वायुर्वा इति अस्यां कारिकायां वर्तते। वायुर्वा इति किमस्ति? वायुर्वा इति अर्थवादस्य एकः अंशः वर्तते। वायुर्वा इत्युक्ते वायुर्वै क्षेपिष्ठा देवता। वायुर्वै क्षेपिष्ठा देवता इति अर्थवादः।
इत्येवम् आदेः अर्थवादस्य मानता तवायुर्वैक्षेपिष्ठा देवता इति वाक्यं श्रुत्वा किम अस्य वाक्यस्य मानता प्रमाणता वर्तते। किम इदं तादृशं वाक्यम् अर्थवाद वाक्यं प्रमाण कोटो भजते अस्ति न वास्ति न विधेयेस्ति धर्मे किम किं वासौ तत्र विद्यते। अत्र विधेयत्वं नास्ति, विधानं न भवति, अनेन अर्थवाद वाक्येन न आदेशः कश्चित् प्राप्यते। धर्मे प्रमाणमस्ति न वास्ति। विध्यर्थवाद शब्दानां मिथोपेक्षा परीक्षयात् विधि वाक्यस्य अर्थवाद वाक्यस्य च विध्यर्थवाद शब्दा मिथोपेक्षा परस्पर मिथः मान परस्परः अपेक्षा परीक्षयात् ज्ञायते। नास्ति एकवाक्यता न प्राप्यते। धर्मे प्रामाण्यं संभवेत् कुतः। यदि चेत् विधिवाक्यं पृथक् किंचित् ब्रूते, अर्थवाद वाक्यं ततः पृथक् ब्रूते। यथा तो आम्रफलस्य विषये चर्चा भवति, तत्रैव यदि चेत् पनसफलस्य चर्चा क्रियते तो उभयोर्मध्ये साम्यं किं वर्तते, माधुर्य साम्यमेव अस्ति। परन्तु अत्र कथयति यत् विधिवाक्यं यत् अस्ति ते तस्य वाक्यस्य अर्थवादेन सह न कश्चित् सम्बन्धः ज्ञायते, एकवाक्यता नास्ति। रामः ग्रामं गच्छति, कृष्णः सेनायां वर्तते, तो उभयोर्वाक्ययोर्मध्ये कः सम्बन्धः? नास्ति कश्चित् सम्बन्धः, एकवाक्यता नास्ति। तस्मात् धर्मे प्रामाण्यं संभवेत् कुतः। तर्हि धर्मे प्रामाण्यं भवेत् अर्थवाद भागः इति संभावनाया क्षयः इति पूर्वपक्षस्य कथनम्। विध्यर्थवादौ साकांक्षौ विधिवादः अर्थवादभागश्च उभावपि साकांक्षौ आकांक्षा परस्पराकांक्षा वर्तते। प्राशस्त्य पुरुषार्थयोः एकेन प्रशस्ति वर्तते, एकेन पुरुषार्थस्य सिद्धिर्भवति। प्राशस्त्य पुरुषार्थयोः साकांक्षौ तेन एकवाक्यता तस्मात् वादानां धर्ममानता। तस्मात् तेन साकांक्षेन आकांक्षायुतेन प्राशस्त्य पुरुषार्थेन च प्राशस्त्येन पुरुषार्थेन च उभाभ्यां प्राशस्त्य पुरुषार्थाभ्यां तो अर्थवाद भागस्य मानता अंगीक्रियते। अर्थवाद भागस्य तो सिद्धेः भवति। अत्र माधवाचार्येण या कारिका विरचिता ततः प्राक् जैमिनी सूत्र मध्ये मीमांसायां मूलं सूत्रं वर्तते। आमनायस्य क्रियार्थत्वादानर्थक्यम तदर्थानां तस्मादनित्यमुच्यते। आमनायस्य क्रियार्थत्वात् आमनायो नाम वेदः, वेदस्य विधिभाग आमनाय इत्युक्ते विधिभाग विधेः अंशः। तो क्रियार्थत्वात् विधिः सर्वदा क्रियायां तो प्रणयति, प्रेरयति, क्रियां कारयति। तो क्रियार्थत्वात् क्रियायाः संपादकत्वात् निरूपणत्वात् आमनायस्य क्रियार्थत्वात् क्रिया अनर्थक्यम अतदर्थानां
अतदर्थानाम अर्थात अर्थवाद वाक्यानाम अनर्थक्यम कथम अनर्थक्यम क्रियार्थाभावे यतो हि तत्र अर्थवाद भागे क्रियायाः संपादनं नैव श्रूयते तस्मात् अनित्यम उच्यते तस्मात् अर्थवाद भागः अनित्यः भवति नास्ति प्रामाण्यकोटौ शास्त्रदृष्ट विरोधाच्च तथा फलाभावात् किमपि फलम् अपि न श्रूयते तादृशस्य वाक्यस्य अर्थवाद भागस्य अन्यानार्थक्यत्वात् अभागे प्रतिषेधाच्च अनित्य संयोगाच्च अनेकानि सूत्राणि तत्र तो प्रणीतानि विद्यन्ते परन्तु सिद्धान्तितं सूत्रमेकं वर्तते विधिनात्वेकवाक्यत्वात् स्तुत्यर्थेन विधीनां स्युः विधिनात्वेकवाक्यत्वात् स्तुत्यर्थेन विधीनां स्युः। तो विधिना तो एक वाक्य विधिना अर्थात आमनायेन आमनायांशेन एक वाक्यत्वा अर्थवाद भाग वाक्यस्य एक वाक्यत्वात् एक वाक्यता परस्पर साकांक्षौ भावपि भागौ भवतः तस्मात् एक वाक्यत्वात् तु धर्मे प्रामाण्यं स्तुत्यर्थेन स्तुति अनेन अर्थवाद भागेन किं भवति प्राशस्त्य निंदांत परम वाक्यम अर्थवादः यत्र कदाचित् प्रशस्ति भवति कदाचित् निंदा भवति तप्राशस्त्येन पुरुषस्य उत्साहः वर्धते तेन उत्साहेन पुरुषः कर्मणि युतो भवति निंदया च पुरुषस्य विरतिः यत् अनेन कर्मणा किमपि न लभ्यते हानिरेव जायते तस्मात् अधर्म सकाशात् तस्य रक्षणं भवति। अनेन प्रकारेण अर्थवाद भागस्य तु प्रामाण्यं जैमिनिना अंगीकृतम् अप्राप्ता चानुपत्ति प्रयोगे हि विरोधः स्यात् विद्या प्रशंसा च इति। इदानीं कथनं किं वर्तते तो विस्तराय काम्य पशुकांडे विध्यर्थवादौ श्रूयेते। काम्य पशुकांडे पशुकांडे पशुयागे पशु अध्याये कांड इति अध्यायवाचकः अपि वर्तते पशु संबंधी यागे विध्यर्थवादो तथा विधिवादः अर्थवाद भागस्य श्रूयेते। यथा वायव्यं श्वेतमालभेत भूतिकामः इति विधिः वायव्यं श्वेतमालभेत वायुदेवतास्य वायव्यं श्वेतम् आलभेत श्वेतपशु आलभेत कथं भूतिकामः इति विधिः वर्तते। वायुर्वैक्षेपिष्ठा देवता वायुमेव स्वेन भागधेयेन उपधावति स एवैनं भूतिं गमयति इति अर्थवादः। अयं भागः अर्थवाद भागः यत्र अनेन भागेन प्राशस्तिः वर्तते। कथं वायव्यं श्वेतमालभेत वायुः देवतायाः वैशिष्ट्यं वायुः शीघ्रमेव फलं प्रयच्छति यथा वायुः वेगेन धावति तद्वदेव तो यजमानस्य फलं शीघ्रमेव पूरयति तस्मात् वायव्यं श्वेतमालभेत इति। तत्र विधिवाक्यगता वायव्यादि शब्द अर्थवाद शब्द निरपेक्षेनैव विशिष्टम अर्थम विदधाति। पूर्व पक्षस्य कथनं वर्तते यत् विधिवाक्ये यत् वायव्य शब्दः वायव्या शब्दः विशिष्टम अर्थम विदधाति नैरपक्षेण न तस्य विधिवाक्यस्य अपेक्षा वर्तते अग्रे किमपि अन्येन वाक्येन किंचित् ब्रूयात् मत्कृते अस्मत्कृते तथा अपेक्षा नास्ति। अर्थवाद शब्दाच्चेत च इतरनैरपेक्षेण्येव भूतार्थम अन्वाचक्षते भूतार्थम अन्वाचक्षते। अर्थवाद शब्दाच्च इतरनैरपेक्षेण अर्थवाद
भागश्च तथैव निरपेक्षेण सर्वं ब्रूते जत भूतिं प्राप्नोति क्षिप्रगामी वायुशोचितेन भागेन तोषितः भागप्रदाये ऐश्वर्यं प्रयच्छति इत्युक्ते रामायण भारतादिदौ इव वृत्तान्तः कश्चित् प्रतीयते। यथा रामायण महाभारतादौ कश्चित् वृत्तान्तः इतिहासम् इत्यादिकं श्रूयते, काचित् कथा तत्र स्वयमेव आगच्छति, कथायाः विस्तारः यथा भवति तद्वदेव विधिवाक्यश्रवणानन्तरम् अर्थवादभागेऽपि तथैव तस्य प्रशंसायां कानिचित् वाक्यानि पठितानि भवन्ति इति। न तु अनुष्ठेयं क्वचित्, परन्तु अर्थवादभागेन अनुष्ठानं विधेयम् इति न गम्यते न विधीयते। अतः एकवाक्यत्वाभावात् नास्ति अर्थवादस्य धर्मे प्रामाण्यम्। एकवाक्यत्वं क्वापि न गम्यते न लभ्यते। यत् विधिवाक्यं पृथक् वर्तते स्वातन्त्र्येण पठितं वाक्यं तत्रैव अर्थवादभागस्यापि स्वातन्त्र्यनिरपेक्षेण पठितत्वात् नास्ति धर्मे प्रामाण्यम् इति सुस्थिरम् इति पूर्वपक्षः। इति पूर्वपक्षे संप्राप्ते ब्रूमः मा भूतपदैकवाक्यता, नास्ति वा एकवाक्यता, मा भूत न भवेत्। वाक्यता पदैकवाक्यता न वर्तते, परन्तु वाक्यैकवाक्यता तो विद्यत एव। वाक्यैकवाक्यता वाक्यं यद्वाक्यं तत्र विधिना प्रोक्तं तस्यैव वाक्यस्य विस्तारः अर्थवादभागे, तस्मात् वाक्यैकवाक्यता प्राप्यत एव। विधिवाक्यं तावत् पुरुषं प्रेरयितुं विधेयार्थस्य प्राशस्त्यम् अपेक्षते। विधिवाक्यं तावत् प्रेरयति, कथयति इदं त्वया कर्तव्यम्, इदं त्वया कर्तव्यं, परन्तु अनेन कर्मणा को लाभः इति सामान्यं तत्र निरूपितः। परन्तु तत्र यथा अधिकाधिकेन उत्साहस्य वृद्धिर्भवेत्, प्रोत्साहनं भवेत्, तत्कृते अर्थवादभागस्य अपेक्षा वर्तते। विधेयार्थस्य प्राशस्त्यम् अपेक्षते। अर्थवादवाक्यं च फलवत् अर्थावबोधपर्यवसितः अध्ययन विधि परिगृहीतेत्वेन पुरुषार्थम् अपेक्षते। ततः पुरुषार्थ पर्यवसित विध्य अपेक्षित प्राशस्त्यं लक्षणावृत्त्या समर्पयत अर्थवादवाक्यं विधिवाक्येन सह एकवाक्यताम् आपद्यते। पुरुषार्थस्य सिद्ध्यर्थम् उत्साहस्य वर्धनाय च तथा च प्राशस्त्याय अर्थवादभागस्यापेक्षा भवत्येव। तेन प्राशस्त्येन पुरुषार्थेन च तस्य एकवाक्यता संभवति। जतः क्षिप्रगामी स्वभावतया शीघ्रफलप्रदो वायुः अस्य पशोर्देवता। वायुः अस्य पशोर्देवता कथं? यतो हि शीघ्र यथा वायुः शीघ्रेण धावति तद्वदेव शीघ्रमेव यजमानस्य कार्यं साधयति। ततः प्रशस्तमिमं वायव्यं पशुम् आलभयत इति वाक्ययोः अन्वयः। इस्तस्मात् प्रशस्तमिमं वायव्यं श्वेतम् आलभेत इति अन्वयः। तस्मात् अर्थवादः धर्मे प्रामाण्यम् इति प्रोक्तम्। अस्मिन्नेवाधिकरणे गुरोर्मतमपि वर्तते। वादोक्तहेत्वपेक्षत्वान् न विधिर्मानतेति चेत् सत्यान्वये स्तुतिद्वारा नापेक्षेते गुरुर्जगौ। यतः वायुः क्षिप्रमेव फलप्रदः, शीघ्रमेव फलप्रदः, अतः वायव्यम् आलभेत इत्येव अर्थवादोक्तहेतुम् अपेक्षा विधि पुरुषं नियुङ्क्ते। विधि किं कुरुते? तो पुरुषं नियोजयति। पुरुषं नियोजयति यत् अर्थवादो वायं श्वेतमालभेत। ततः
सापेक्षत्वात् अप्रामाण्यम इति पूर्वपक्षः। प्राभाकरस्य मते सापेक्षत्वात् अर्थवादस्य अप्रामाण्यम इति अंगीकृतम्। विमतं कर्मानुष्ठेयम्, परंतु कर्मानुष्ठेयं किंतु फलप्रद देवतोपेतत्वात्, देवता फलं प्रयच्छति। जतो हि मीमांसकानां यावन्तः सिद्धान्ताः विद्यन्ते तत्र फलप्रदायकाः देवताः विद्यन्ते। तस्माद् फलप्रद देवतोपेतत्वात् अनेन अर्थवाक्येन फलप्रदस्य देवतायाः ज्ञानं भवति। राजसेवादिवत् इत्यनुमानं यदि अर्थवादे विवक्ष्यते, यथा राजसेवादौ नियुक्तः कश्चित् पुरुषः वर्तते, राजसेवया किं लभ्यते? धनं लभ्यते। राजसेवया बिना धनं विना कश्चिदपि तत्र सेवायां नियुक्तो न भवति। तस्मात् राजसेवादिवत् यदि अत्र मन्यते तदानीम् आगमप्रमाणस्य विधिवाक्यस्य मानान्तरम् आपेक्षत्वं मानान्तर सापेक्षत्वं स्यात्, न तो एवं विवक्षितं, न तथा अस्ति। किंतु फलप्रद देवता तोषकत्वोत्पत्त्यान् पंथा सम्मुखेन कर्म प्राशस्त्यम उपलक्ष्यते। परंतु फलप्रद देवता या वर्तते तस्याः देवतायाः प्राशस्त्यम अर्थवाद भागेन परिगणितं स्तुतिकृता। तथा सति प्रशस्तं कर्म अनुष्ठेयम् इत्यस्मिन्नर्थे सार्थवादस्य विधेः पर्यवसानात् एकवाक्यता लभ्यते। तथा सति अनेन विधिना अनेन प्रकारेण विचार प्रसंगेन विधिवाक्यस्य अर्थवादेन स एकवाक्यता भवति। तत् कुतः सापेक्षत्वं? तर्हि सापेक्षत्वं यत् पूर्वपक्षेन उद्घाटितं तत् सापेक्षत्वम् इदानीं न लभ्यते। तस्माद् विधि प्रमाणम् इति राद्धान्तः। तस्मात् विधि प्रमाणम् इति विद्यते इति तस्माद् विधि प्रामाण्यम् इति राद्धान्तः। इदानीं कश्चित् अन्यः अपि विचारः अत्रैव सम्भवति। यत् सिद्ध प्रमाण भावश्च धर्मे वेदस्य सर्वशः विध्यर्थवाद मंत्राणां उपयोग अधुना उच्यते। सिद्ध प्रमाण भावं चोदनांशे वेदं त्रिधा विभज्य किं तावन्मात्रस्यैव प्रामाण्यम् उत सकलस्य विचार्यते, न विधिरेव किं तर्हि विध्यर्थवाद मंत्राणां सर्वेषां सर्वशः सर्वप्रकारं विधिस्तुति स्मृतिभिर्धर्म प्रतीतौ उपयोगः प्रतिपाद्यते। पुनश्च पूर्वपक्षः वर्तते अर्थवादा निराकांक्षा भूतार्थ प्रतिपादनात् विद्युद्देशः धर्माधर्मौ विद्युद्देशः समाप्यन्ते विशिष्टार्थ विधानतः। अतः यथा श्रुति गृहीतानि तावत् सन्तम् असन्तं वा भूतम् अर्थम् अन्वाचक्षते। स्वाध्याय विधिना स्वाध्यायोऽध्येतव्यः यद् उच्यते तत्र स्वाध्याय विधिना वेदः पुरुषार्थाय नीयते। सर्वस्तेन अर्थवादानां प्राशस्तेन प्रमाणता इति तेन प्रमाणता अर्थवादस्यापि प्रमाणता। स्वाध्याय विधिना दृष्टार्थत्वात् सकलस्य वेदस्य प्रयोजनवत् अर्थ पर्यवसानं बोधितम्। अर्थवादानां च भूतार्थ प्रतिपादनेन प्रयोजनानाम् अवाप्तिर्यस्ततो लक्ष्यमाणः क्षिप्रदेवता देवद साध्यं कर्म क्षिप्रमे फलं ददाति इति प्राशस्त्य रूपः अर्थः। अतः अर्थवाद भागस्यापि प्रामाण्यम् असमाभिः अंगीक्रियते। ओम विष्णोरातमसि विष्णोः स्नप्तेस्थो विष्णोः शूरसि विष्णोर्ध्रुवोऽसि
वैष्णवमसि विष्णवे त्वा। ओम विष्णवे नमः, ओम विष्णवे नमः, ओम विष्णवे नमः।